ନମସ୍କାର, ଜୟ ଜଗନ୍ନାଥ। ମୋର ଆଉ ଗୋଟେ ନୂଆ ଭିଡ଼ିଓକୁ ଆପଣମାନଙ୍କୁ ସ୍ୱାଗତ। ଆଉ ଆଜି ଆମ କାର୍ତ୍ତିକେଶ୍ୱରଙ୍କର ବିସର୍ଜନ ହେଉଛି। ଆଉ ଚାଲନ୍ତୁ ଯିବା, ଦେଖିକି ଆସିବା। ଆମେ ବି ଦୁଇ ଜଣ ଯାକ ଯାଉଛୁ ଦେଖିବା ପାଇଁ। ଚାଲନ୍ତୁ ଯିବା। ବନ୍ଦ କରିଦିଅ। ओम फला फला नित्या फला फला पुष्पाय विश्वानि बृहस्पति प्रशस्ता। ये हो जामा आंटी, ये देखो, ये हो जामा आंटी। ओम असंधरवधानस्तो घनाघने सहस्रं च घृतस्य धारा अरुषणवाजकष्टबिन्धवन्यमानः। ओम कन्या कन्या हन्दपुर हन्दपुरुषः प्रवाहाने दुर्गे प्रतानो सहस्र। ये ଦି ଜଣ ଆମ ହିରୋଇନ। ଇଏ ଗୋଟେ, ସିଏ ଗୋଟେ। ଇଏ ବଡ ହିରୋଇନ, ଇଏ ତାଠୁ ବଡ ହିରୋଇନ। ଓମ ମଙ୍ଗଳः ପିଣ୍ଟୁ ନନା ଆମର ରୋଷେଇ କରୁଛନ୍ତି। ପିଣ୍ଟୁ ନନା। तथास्तैव स्थितब्रह्मा मध्यमत्रो गणः स्मृत्वाः ककौचसागरः स्तपः स्तपति पचमिदिने उदारे सर्वतीर्थानि चिन्तयमत्वा तत्र नमस्कार करः। ओम गणनांगत्वा गणपति हवामहे, प्रियाणांगत्वा प्रियपति हवामहे, निधीनांगत्वा निधिपति हवामहे। वसुः ममः व्यापदाति गर्भधमक्रमद्वासे गर्भधः। ओम भूर्भुवस्वः गणपतये नमः। गणपति महावय्यामि गणपति प्रागच्छ। ओम भूर्भुवस्वः वरुणाय नमः। वरुण महावय्यामि गणपति प्रागच्छ। ओम भूर्भुवस्वः आदित्य द्रवग्रभ्य नमः। आदित्य द्रवग्रभ्य महावय्यामि आदित्य द्रवग्रभ्य प्रागच्छ। भूर्भुवस्वः इन्द्रादि दशदिगपालभ्य नमः। दशदिगपाल महावय्यामि दशदिगपाल प्रागच्छ। भूर्भुवस्वः ग्रामपत्नीभ्यो यः मण्डली आगच्छ यः कृष्णस्य वयवहः संस्थापन समेधान समेधन सकलीकरण अवगण्हन धनुर्मण्डलिपुर्यः परमित्रणः दिदशवस्त्राः दर्शयति। वरस्तद्वारंशदेवताभ्यो यहमन्वासनमहापत्ये पदाश्रमहापत्ये शिरसे अर्घ्यं स्वाहा शुद्धवारिदलस्नानं समर्पयामि। पञ्चावृत्तेन स्नानं समर्पयामि। गन्धापुष्पसिन्धूरमाल्यपुष्पवस्त्रालङ्कार धूपः दीपः हिताधिपतये। ଏଇଟା ମୋ ହିରୋଇନ କିଏ? ଦେଖ ଦେଖ, ଏଇଟା ଗୋଟେ ହିରୋଇନ। ସେ ଯୋଉ ଉଠେଇଲା, ମୁଁ ବେଶୀ ଗପିଲି। ଦେଖ ହିରୋଇନ, ଦେଖ। ହଁ, ଗପ ଶୁଣୁଥା, ମୁଁ ତ କହୁଛି ଗପ ଶୁଣୁ। ଇ ଖାଲି ଅନେଇ ଚାର ଗୋଟେ ମାରିଦେଲ ଫଟୋ। ଆରେ ଇଏ ସତରେ ଫଟୋ। अरपस्वै प्रदायिनी स्तनो कामं प्रतिदेवी सदा मङ्गलकारिणी। अङ्गभर्भस्वग्रामदेवताय तव अभय चरणारिण्य गणे भगवति प्रभु शुभाङ्गल शुभाः समर्पयामि। समर्पये घटस्थपञ्चदेवाय। घटस्थमस्तिरो भव, घटस्थमस्तिरो भव, घटस्थमस्तुतिरो भव, घटस्थं अस्तुतिरो भव। ଧୋଇକି ଆଣି ଚାଲବା ନା ଗୁଲୁ, ଧୋଇକି ଆଣିଛି ସେଠି। ଖଳି ପକେଇ ନାହିଁ, ବ୍ୟସ୍ତ ଅଛି। ବସି ଯାଉନ, ଆଗକୁ ବସୁନ। ଠିଆ ହେଇକି ବସ ବା।